घोरकष्टोद्धरणस्तोत्रम्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता। त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं। सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नवस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो। लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव। श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नवस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं। प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिं सुकीर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिं सुकीर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं भीतिं क्लेशं त्वं हराशु त्वदैन्यं। त्रातारं नो वीक्ष ईशास्तजूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते। घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं। भावासक्तिर्चाखिलानन्दमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तस्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिं सुकीर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमकृत्सद्गुरुस्त्वं। त्वं सर्वस्वं नो प्रभो विश्वमूर्ते। घोरात् कष्टादुद्धरस्मान्नमस्ते। पापं तापं व्याधिमाधिं च दैन्यं। भीतिं क्लेशं त्वं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वतो देयं त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरस्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिर्चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरस्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्यतो भक्त्या स श्रीदत्तप्रियो भवेत्। इति श्रीवासुदेवानन्दसरस्वती विरचितं घोरकष्टोद्धरणस्तोत्रं सम्पूर्णम्।